व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य पंचमाध्यायस्य द्वितीयपादस्य व्याख्यानं प्रचलति। अद्य पंचमाध्यायस्य द्वितीयपादस्य लोमादि पामादि पिच्छादिभ्यः शने लचः प्रज्ञाश्रद्धार्चाभ्योऽणः तपःसहस्राभ्यां विनीनि अणच ऊषशुष मुष्कमधोरः एतेषां सूत्राणां व्याख्यानं क्रियमाणं वर्तते। लोमादि पामादि पिच्छादिभ्यः शने लचः इति सूत्रस्य विषये काशिकाकारः वदति लोमादिगणपठितेभ्यः पामादिगणपठितेभ्यः पिच्छादिगणपठितेभ्यः यथासंख्यं श न इलच इत्येते प्रत्ययाः भवन्ति मत्वर्थे। मतु प्रत्ययोऽपि भवति चकारात्। अत्र यतो हि त्रयः गणाः त्रयश्च प्रत्ययाः, अतः यथासंख्यमनुदेशः समानम् इति परिभाषा व्यवस्थया लोमादिगणपठितेभ्यः श प्रत्ययः, पामादिगणपठितेभ्यः ने प्रत्ययः न प्रत्ययः, पिच्छादिगणपठितेभ्यः इलच प्रत्ययः इत्येवं प्रत्ययाः भवन्ति। चकारात् मतु प्रत्ययो भवति। कस्मिन् अर्थे? मत्वर्थे, अर्थात् प्रथमान्तात् अस्य अस्मिन् इत्यर्थे। अत्र लोमादिगणे पठितः शब्दः लोम शब्दः पूर्वं वर्तते। तो लोम अस्ति अस्य इति विग्रहे अत्र लोम शब्दात् यद्यपि मतु विधायक सूत्रेण मतुपः प्राप्तिर्भवति, किन्तु तत् सूत्रं प्रवाद्य अनेन श प्रत्ययः विधीयते। तेन लोमशः इति सिद्ध्यति। पक्षे इलच मतु प्रत्यय कृते सति लोमवान् इत्यपि सिद्ध्यति। एवमेव पामादिगणपठितेभ्यः शब्देभ्यः न प्रत्ययः भवति। यथा पामः अस्ति अस्य इति पामनः, अत्र न प्रत्ययः। यदा न प्रत्ययः न भवति तदा अत्र मतुः अधिकारात् अत्र मतु प्रत्ययो होते पामवान् इति भवति। एवं पिच्छादिभ्यः इलच प्रत्ययः भवति। पिच्छादिगणपठितेभ्यः पिच्छः अस्ति अस्य इति विग्रहे अत्र लिच् प्रत्यय कृते सति पिच्छिलः मतु सति अत्र पिच्छवान् एवं उरसिलः उरस्वान् उरशब्दात्। तो एवं एतेषां प्रत्ययानां स्थितिः वर्तते। लोमादिगणे तावत् लोमन रोमन वल्गु बभ्रु हरि कपि शूनि तरु एते शब्दाः पठिताः। पामादिगणे पामन वामन हेमन श्लेष्मन कद्र बलि श्रेष्ठ पलल सामन एते प्रत्ययाः सन्ति। अत्र एकं गणसूत्रमपि वर्तते। अंगात् कल्याणे अपरं सूत्रं वर्तते शाकी पलाली द्रवाम ह्रस्वत्वं च तृतीयं सूत्रं वर्तते विश्वगित्युत्तर पदलोपश्चाकृत संधेः चतुर्थं सूत्रं वर्तते
लक्ष्म्या अणच। तो एवं पामादिगणे पामादयः शब्दाः पठिताः अंगात् कल्याणे शाकी पलाली ध्रुवां ह्रस्वत्वं च विश्वगित्युत्तरपदलोपश्चाकृत संधेः लक्ष्म्या अणच एतानि चत्वारि गणसूत्राण्यपि सन्ति। पिच्छादिगणे तावत् पिच्छ उरस ध्रुवका क्षुवका जटा घटा कलाः क्षेपे इति एकं गणसूत्रं। वर्ण उदक पंक प्रज्ञा एते शब्दाः पिच्छादिगणे पठिताः सन्ति। तो एवं पिच्छाद एतस्य सूत्रस्य लोमादि पामादि पिच्छादिभ्यः शने लचः एतस्य व्याख्यानं काशिकाग्रन्थे वर्तते। भाष्यकारः तावत् अत्र विचारयति नो प्रकरणे दद्रवा ह्रस्वत्वं च, अर्थात् पामादिगण पठितेभ्यः शब्देभ्यः यदा न प्रत्ययस्य विधानं भवति मतुवर्थे तत्र दद्रू शब्दः यः वर्तते तस्य ह्रस्व विधानमपि करणीयम्। यदा दद्रू इति शब्दः दीर्घ ऊकारान्तः वर्तते, तो दद्रूः अस्ति अस्य दद्रूणः इति रूपं जायते। तत्र दद्रूणः इति रूपं स्यात्, दृश्यते दद्रूणः इति। अतः दद्रू घटकस्य ऊकारस्य ह्रस्व विधानं भवति न प्रत्ययस्य कर्तव्यतायां। तेन न प्रकरणे दद्रवा उपसंख्यानं कर्तव्यं ह्रस्वत्वं च वक्तव्यम्। एवं दद्रुणः इति तत्र व्याख्यानम् एतस्य कृतं भगवता भाष्यकारेण कात्यायनेन च। अत्यल्पमिदमुच्यते। भाष्यकारः कथयति केवलं दद्रु शब्दस्य ह्रस्वः न भवति, परन्तु अन्य शब्दाः अपि गृहीतव्याः भवन्ति। केचते अतः अत्यल्प उच्यते, केवलं दद्रु शब्दस्य ह्रस्व विधानं नोचितम्, अपि तु अन्येपि एवं भूताः शब्दाः सन्ति। केचते शाकी पलाली दद्रूणां ह्रस्वन्तं चेति वक्तव्यम्। अर्थात् शाकी शब्दः अपि वर्तते, पलाली शब्दः अपि वर्तते, दद्रु शब्दः अपि वर्तते। तो शाकिनं पलालिनं दद्रुणम् इति एते प्रयोगाः भवन्ति अत्र ह्रस्वत्वे सति न प्रत्ययस्य विधाने। अत्र एवमेव अत्र एकः शब्दः वर्तते। अत्र न प्रकरणे दद्राह्रस्वत्वं न प्रकरणे, अत्र प्रकरण शब्दस्य किं तात्पर्यः, का तात्पर्यं वर्तते। कैयटः कथयति प्रकरणं नाम प्रस्तावः, अत्र प्रस्ताव शब्दः इति वर्तते। शाकी इति शब्दस्य वर्तते महशाकं शाकी, एवं नाना जातीय शाक समाहारः वा शाकी शब्देन कथ्यते। पलाली इति शब्दस्य तात्पर्यं किं भवति, तत्र पलालक्षोदः। तो पलालक्षोदः इत्युक्ते कश्चन द्रव्य विशेषः वर्तते यस्य कृते अयं शब्दः प्रयुक्तः वर्तते, अथवा तत्र लोकभाषायां यत् धान्यकोद्रवादीनां यत् तृणं भवति तस्य कृते अपि पलाली इति शब्दः प्रयुज्यते। लोके पलाली, यथा साम्प्रतं तत्र हरियाणा क्षेत्रे अन्य क्षेत्रस्य पलाली इत्यस्य दाह भवति यस्य कृते चिन्तनं क्रियते सर्वकारैः, तत्र तद्द्रव्यं पलाली इति शब्देन उच्यते। अतएव अत्र कैयटः कथयति अथवा भिन्नानि शालिकोद्रवादि पलालानि पलाली इति उच्यते। तो एवं विश्वगित्युत्तरपद लोपश्चाकृत संधे, तो अनया रीत्या ज्ञायते यत् पलाली इति शब्दः संस्कृत शब्दः वर्तते, हिंदी शब्दः नास्ति अयम्, न तु हरियाणी भाषायामेव वर्तते। कुत्रचित् पियरा इत्यपि उच्यते, परन्तु मुख्य शब्दः पलाली इत्येव वर्तते। संस्कृत भाषायाम् एतस्य प्रयोगः शब्दस्य अत्र भगवता भाष्यकारेण विहितः वर्तते। कैयटः अपि तद्विषये कथयति अथवा भिन्नानि शालिकोद्रवादि पलालानि एवं रूपेण कैयटः एतस्य व्याख्यानं विदधाति। अग्रे तावत् विश्वगित्युत्तरपदलोपश्चाकृत संधेः विश्वगित्युत्तर इति संख्यानं कर्तव्यम्, उत्तरपदलोपश्च अकृत संधेः वक्तव्यः। विषग्गतान्यस्य इति विषुणः
अत्र विश्वक् शब्दः वर्तते। अत्र विश्वक् इत्यत्र विषु अंच इति वर्तते। विश्वम् अंचति इति विश्वक्। अत्र यदा विश्वक् इति शब्दस्य पाठः वर्तते पामादिगणे, यदा अत्र नौ प्रत्ययः भवति मतुवर्थकः, तदा विश्वक् इत्यत्र उत्तरपदं यद् वर्तते अंच इति तस्य लोपः भवति, तेन विषु इति अवशिष्यते। अतः विषुणः इति रूपं जायते इति तात्पर्यम् एतस्य वर्तते। अतएव अत्र कैयटः अपि एतस्य व्याख्यानं वदति। विषु इति शब्दः नानार्थकः। विषु नाना अंचति इति विषु विश्वंचि अत्र संधि भवति। अकृत संध्या विषु अंच इत्यवस्थायामेव उत्तरपदस्य लोपः भवति। यदा कृत संधे विश्वंच लोपः तर्हि विष इति अवशिष्टः स्यात्, तेन विष्णः इति रूपं स्यात्, विष्णुः इति रूपं न स्यात्। अतएव अकृत संधेः उत्तरपदस्य लोपः भवति इति कैयटेन कथितम्। तेन विश्वम् अंचति विषु अंच इत्यवस्थायां विश्वम् अंचति इति विग्रहे अत्र किप्च इति सूत्रेण किप् प्रत्ययस्य सर्वापहार लोपः भवति। संधेः प्रागेव अत्र विषु अंच इत्यवस्थायाम् अंच इति पदस्य लोपः भवति इति तात्पर्यं वर्तते। विश्वक् गतानि अस्य इति विष्णुः इति एतस्य तत्र सन्धिविच्छेदोऽपि कृतः वर्तते। विश्वगञ्चितानि, विश्वगञ्चितानि अर्थात विश्वगतानि, अर्थ प्रदर्शनम् अत्र विश्वगतानि इति वर्तते। प्रयोगस्तावत् तत्र विश्वञ्चितानि इत्येव वर्तते। विश्वगञ्चितानि अर्थात विश्वगतानि, विश्वगतं गमनम् येषाम् इत्यर्थः। तत्र विष्णु शब्देन विषुवद् आख्यः कालः उच्यते। विश्वगतानि विश्वञ्चितानि अर्थात विषु उपलक्षित कालः अत्र गतः वर्तते। तस्य हि नानागतानि दिनानि सन्ति, तदाश्रयत्वात् दिवसान्तराणां न्यूनाधिक भावस्य कथनं वर्तते अत्र। तथा वायुः मृत्युश्च विषुणः इत्यपि व्याख्यानं वर्तते। तथा अन्योपि अनवस्थितः प्रकृतिः मनुष्यादिः विष्णुः भवति। तत्र वृत्ति विषये गमनक्रिया अंतरभावात् विश्वगमनम् अस्ति इत्येवमपि वायवादेः अभिधानं विश्वक् इति पदेन भवति इति कैयटः व्याख्यातवान्। तो इत्थम् एतत् सूत्रस्य व्याख्यानं भवति। अग्रे तावत् सूत्रं वर्तते प्रज्ञा श्रद्धार्चाभ्योऽणः। एतस्य व्याख्यानविषये अत्र काशिकाकारः कथयति प्रज्ञा श्रद्धा अर्चा वृत्ति इति शब्देभ्यः ण प्रत्ययः भवति मतु वर्तते। मतु सर्वत्र समुच्चीयते। यद्यपि यत्र चकारादि ग्रहणं नास्ति येन मतु प्रत्ययस्य समुच्चयः स्यात्, तथापि क्वचित् चकारं विनापि समुच्चयः इति कृत्वा अत्र सर्वेषु तत्र मतुवर्थे भिन्न प्रत्यय विधायकेषु सूत्रेषु तत्र मतुप इत्यपि समुच्चीयते। तेन सूत्रेण कथिताः प्रत्ययाः भवन्ति, मतु प्रत्ययो भवति। अतएव यथा अत्र प्रज्ञा श्रद्धा अर्चा वृत्ति इति शब्देभ्यः ण प्रत्ययः भवति, मतु प्रत्ययो भवति। तेन प्रज्ञा अस्ति अस्य, श्रद्धा अस्ति अस्य, अर्चा अस्ति यस्य, वृत्तिः अस्ति अस्य इति विग्रहे ण प्रत्यय कृते सति प्राज्ञः श्राद्धः आर्चः वार्तः इति रूपं जायते। किंतु मतु प्रत्यय कृते सति प्रज्ञावान श्रद्धावान अर्चावान वृत्तिमान इत्यपि अर्थो जायते। तो एवं अत्र मतु प्रत्ययः ण प्रत्ययः प्रत्ययद्वयस्य विधान भवति प्रज्ञा श्रद्धा अर्चा वृत्ति शब्देभ्यः इति एवं रूपं व्याख्यानम् एतस्य जातम्। काशिकारीत्या भाष्यकारः अत्र अधिको न वदति, किन्तु सामान्य रूपेण तस्य विधानं कथयति। अत्र यतो हि सूत्रस्य मुख्यं स्वरूपं प्रज्ञा श्रद्धा च भ्योणः इत्येव वर्तते, वृत्ति शब्दस्य ग्रहणं तत्र न कृतः वर्तते। अतएव अत्र वृत्ति विषये अत्र चिन्तनं भवति यद् वृत्ति शब्दस्य पाठः करणीयो वा न वा करणीयः
इति। काशिकाकारस्तु वृत्ति शब्दम आदाय तद घटितम सूत्रम अत्र उक्तवान्, किंतु भाष्यकारः यत् सूत्रम व्याख्यानाय चितम तत्र प्रज्ञा श्रद्धा च अभ्योणः इत्येव सूत्रम वर्तते। किंतु अष्टाध्यायी ग्रंथे तावत् कीदृशः पाठः इत्यपि ज्ञातव्यं वर्तते। अत्र अष्टाध्यायी पाठे तावत् प्रज्ञा श्रद्धार्चाभ्योणः इत्येव सूत्रं वर्तते। अर्थात काशिकाकारः प्रायः इत्थं विदधाति यत्र भाष्यसिद्धः यः पाठः सूत्रस्य भवति तमेव पाठं स्वीकरोति प्रायः इत्थं दृश्यते। यतो हि भाष्यकारः वृत्तिशब्दस्य पाठं तत्र मनुते इति कृत्वा अत्र वृत्ति घटितः पाठः सूत्रस्य प्रज्ञा श्रद्धार्चा वृत्तिभ्योणः इति सूत्रपाठः स्वीकृतः वर्तते काशिकाकारेण। किंतु यः अष्टाध्यायी ग्रन्थः तत्र प्रज्ञा श्रद्धार्चाभ्योणः इति पाठः भाष्य ग्रन्थः अपि तथैव भाष्येपि तथैव सूत्रस्य पाठः वर्तते। अतएव वृत्तेश्च इति तत्र वार्तिकं प्रस्तौति। वार्तिककारः कथयति अत्र वृत्तिशब्दस्यापि पाठः करणीयः। वार्तः वृत्तिः अस्ति अस्य तद् वार्तम् इति रूपसिद्धिः भवति। एतद्विषये कैयटः सम्यक् व्याख्याति। सः कथयति वृत्तिशब्दः अविच्छेद प्रतिविधानादिषु वर्तते। इह प्रज्ञाशब्दः स्वार्थे अणिविहितः प्राज्ञः व्याकरणम् इति भाव्यम्। यथा कृतपूर्विकटम् इति कृतग्रहणात् तद्धित प्रयोगे षष्ठ्य भावः। यदा तु प्रज्ञा शब्दात्मत्वर्थीयः अणः प्रत्ययः विधीयते तदा प्रज्ञावतः प्राधानात् प्रज्ञान क्रियायाः उपलक्षणत्वात् अत्र अनादिर्भावात् व्याकरणादिभिः कर्मभिः संबंधः भावः इति तात्पर्यं स्यात्। केचित् अत्र गुणभूतया प्रज्ञान क्रियया व्याकरणादीनां संबंधम् इच्छन्तः प्राज्ञो व्याकरणम् इति भवितव्यम् इत्यपि व्याख्यातवन्तः। विषयत्व विवक्षायां तु प्राज्ञो व्याकरणे इति तत्र स्वरूपं भवति। इत्थम् अत्र विचारं प्रस्तुतवान् भाष्यकारः। अग्रे तावत् सूत्रद्वयमादाय सहैव व्याख्यानं वर्तते। सूत्रं भवति तपः सहस्राभ्यां विनीनि, अपरं सूत्रं वर्तते अणच्च। काशिका ग्रन्थे तावत् तपः सहस्राभ्यां विनीनि इति सूत्रस्य अर्थः व्याख्यातः वर्तते। तपः सहस्राभ्यां विनि इनि इति इत्येतौ प्रत्ययो भवतः मत्वर्थे। प्रत्ययार्थोस्तु यथा संख्यम सर्वत्रैव अस्मिन् प्रकरणे नेष्यते। यद्यपि सर्वत्र यदा प्रकृतिः तत्र प्रकृति समान संख्या का प्रत्यय उपसमान संख्या का वर्तेते ततः यथा संगमनुदेशा समानाम इति रीत्या अत्र तपः शब्दात् विनि प्रत्ययः सहस्र शब्दात् अत्र इनि प्रत्ययः स्यात् इत्येवमेव व्यवस्था भवितुमर्हेत्। किन्तु अत्र व्याख्यानं करोति काशिकाकारः कथयति अत्र यथा संख्यं नेष्यते। प्रत्ययार्थयोस्तु यथा संख्यं सर्वत्र विद्यते किन्तु अस्मिन् प्रकरणे नेष्यते। कथमिति चेत् यतो हि तपस्वी इत्यपि प्रयोगः दृश्यते, सहस्री इत्यपि प्रयोगः दृश्यते, सहस्रवी इत्यपि प्रयोगः दृश्यते। अतः तत्तत् प्रयोगस्य सत्वात् अत्र सर्वत्र अस्मिन् प्रकरणे नेष्यते। तो तपः अस्ति
अस्य अस्मिन् वा विद्यते तपस्वी सहस्री असंतत्वात् अदंतत्वात् सिद्धे प्रत्यय पुनर्वचनम अणावाक्षमेण बाधा मा भूत सहस्रात्तु ठन अपि बाध्यते। तो एवं एतस्य व्याख्यानम् अत्र कृतम्। अत्र काशिकाकारेण अणच इति सूत्रस्य व्याख्यानं करोति काशिकाकारः। कथयति सः तप शब्दात् सहस्र शब्दात् अण् प्रत्ययोऽपि भवति तेन तापसः सहस्रः। अत्र प्रश्नः भवति अत्र तपः सहस्राभ्यां विनीनि अण् च इत्येवम् एकमेव सूत्रं स्यात्, अण् च इति पृथक् सूत्रं किमर्थं कृतम्? तदा उच्यते उत्तरार्थः यथा संख्यार्थश्च, अर्थात् उत्तरार्थः क्रियते अथ च तप शब्दात् सहस्र शब्दात् तत्र विनीनि अत्र यथा संख्यमपि स्यात् तदर्थमपि क्रियते। अण् प्रकरणे ज्योत्स्नादिभ्यः उपसंख्यानम्, अत्र ज्योत्स्नादिभ्यः अण् प्रकरणे अण् प्रत्ययस्य तत्र उपसंख्यानं करणीयं। ज्योत्स्ना विद्यते अस्मिन् पक्षे इति ज्योत्स्नः पक्षः, तमिस्रा विद्यते यस्मिन् पक्षे इति तामिस्रः कौण्डलः, कुतुपः वर्तते यस्मिन् काले इति कौतुपः कालः, एवमेव विसर्पः वर्तते इति वैसर्पः। तो एवं विपादी वर्तते यस्मिन् पक्षे इति वैपादिकः। तो एवं एतेषाम् अपि विचारः अत्र काशिकाकारेण विहितः। पश्यामस्तत्र अत्र भाष्यग्रन्थं भाष्यकारः कथयति किमर्थं तपः शब्दाद् विधीयते न असन्तात् इत्येव सिद्धम्। अत्र असन्तात् विनीनि इति सूत्रं स्यात्। तपः शब्दः अपि तत्र असन्तः विद्यते अर्थात् तस्मात् विनिः प्रत्ययः स्यात्। तो अत्र तपः शब्दात् विनिः इति विधीयते, असन्तात् इति कथं न विधीयते? उच्यते तपसः विन वचनम अण् विधानात्। तपसा विन वचनम क्रियते किं प्रयोजनम्? अण् विधानात्। तपः शब्दात् अण् प्रत्ययस्य विधानं भवति। सविशेष विहितः वर्तते, सामान्य विहितं विनयं बाधेत। अण् प्रकरणे ज्योत्स्नादिभ्यः उपसंख्यानम्, अण् प्रकरणे ज्योत्स्नादिभ्यः उपसंख्यानं कर्तव्यम्। अर्थात् ज्योत्स्ना शब्दादपि तमिस्रा शब्दादपि कुण्डल शब्दादपि कुतुब शब्दादपि विपाद शब्दादपि तत्र अन्यस्य प्रत्ययस्य विधानं यथा स्यात् तेन तपः शब्दात् अण् प्रत्ययस्यापि विधानं भवति। अतएव अत्र उच्यते अण् विधानात् तपः शब्दात् अण् विधीयते सविशेष विहिता सामान्य विहितं विनं बाधेत। अतः विन प्रत्ययस्यापि कथनं वर्तते। अण् प्रकरणे ज्योत्स्नादि व्यवसंख्यान प्रकरणे ज्योत्स्नादि शब्दाः अपि तत्र उपसंख्यायन्ते। तेन ज्योत्स्ना अस्ति अस्य इति ज्योत्स्नः, तमिस्रा अस्ति अस्मिन् इति तामिस्रम्, कुण्डलः अस्ति अस्मिन् इति कौण्डलः, कुतुपः अस्ति अस्मिन् काले इति कौतुपः, विपात अस्ति यस्मिन् इति वैपादः वैपादिकः। एवं रूपेण समेषामपि ग्रहणं भवति। एतादृशं व्याख्यानम् एतत्सूत्र कृतं वर्तते भगवता भाष्यकरणे। अत्र सूत्रद्वयमपि अत्र एकत्रैव व्याख्यातः वर्तते। अग्रे तावत् सूत्रमस्ति ऊष शुषि मुष्क मधोरः इति सूत्रस्य व्याख्यानं भवति। अत्र पूर्वं भाष्यकाररीत्या एतस्य सूत्रस्य व्याख्यानं वयं पश्यामः। काशिकाकारस्तावत् कथयति ऊष शुषि मुष्क मधोरः, अर्थात ऊष शब्दात् सुषि शब्दात् मुष्क शब्दात् मधु शब्दात् अत्र मतुवर्थे र प्रत्ययस्य विधानं भवति। यथा ऊषः अस्ति अस्मिन् क्षेत्रे इति विग्रहे अत्र ऊष शब्दात् अत्र र प्रत्ययः भवति। तेन ऊष र इति जायते। स्वादिकारे कृते सति ऊषरः इति सिद्ध्यते। एवं सुषि शब्दः बनते। सुषि छिद्रम् अस्ति अस्मिन् इति विग्रहे तस्य स्वरूपं क्या स्यात्?
शुषिर इति स्यात्। एवमेव तावत् अपरः शब्दः वर्तते मुष्क इति। मुष्कः अस्ति अस्य इति मुष्करः पशुः। सुशिरं काष्ठं वर्तते, अत्र मुष्क शब्दात् र प्रत्यय होते हैं, मुष्करः इति जायते। एवं मधु, मधु अर्थात तत्र तस्य मधुर इति शब्दस्य तत्र मिष्टं, मिष्टं मधुरम् एवं वक्तुं शक्यते। अतः मधुरम् अस्ति अस्मिन् असौ मधुरः। अग्रे तावत् अत्र उच्यते इति करणः विवक्षार्थः सर्वत्राभिधेय नियमं करोति। अत्र इति करणं यद् वर्तते तत्र इति करणः विवक्षार्थः सर्वत्राभिधेय नियमं करोति। यह न भवति उषः अस्मिन् घटे विद्यते, मधु अस्मिन् घटे विद्यते, तदर्थे न भवति। अवति समर्थे अर्थे वर्तते, तेन तथा भवति। ऊषरं क्षेत्रं, शुशिरं जलम्। एवमेव अत्र समेषां व्याख्यानं सुशिरं काष्ठं मुष्करः पशुः मधुरः गुडः इति करणः विवक्षार्थः सर्वत्र विधेय नियमं करोति। यह न भवति उषा अस्मिन् घटे विद्यते, मधु अस्मिन् घटे विद्यते, अत्र भवति। रप् प्रकरणे ख मुख कुंजेभ्य उपसंख्यानम्, अर्थात ख शब्दात् मुख शब्दात् कुंज शब्दादपि र प्रत्ययः भवति। खम अस्ति अस्य इति कंठ विवरम, महत् इति खरः, मुखम अस्ति अस्य इति सर्वस्मिन् वक्तव्ये मुखरः। एवमेव कुंजौ अस्ति अस्य। एवं एतादृशमपि विचारं प्रस्तौति अयं यन्त्रविशेषः। अग्रे तावत् उच्यते यत् र प्रकरणे खम कुंजेभ्यो उपसंख्यानं खम अस्ति कंठ विवरम इति महत् खरः। अतएव महत् खरः कंठ विवरः, यत् खरः इत्युक्ते महत् खरः। एवं मुखम अस्ति इति अस्मिन् वक्तव्ये इति मुखरः। कुंजौ अस्ति अस्य इति कुंजरः, र प्रत्यय कृते सति। एवं हस्ति हनु कुंज शब्देन उच्यते। एवं अग्रे तावत् उच्यते कुंजौ अस्तः अस्य इति कुंजरः। मुखम अस्ति अस्य इति सर्वेषां वक्तव्ये मुखरः। हस्ति हनु अत्र कुब्जेन। एवं हस्ति हनु कुंज शब्देन उच्यते। तो अत्र एतस्य व्याख्यानं कथं स्यात्? यतो हि अत्र हस्त हनु कुंज शब्देन गृह्यते, तो तेन अत्र कुंजर इति शब्दस्य अर्थः भवति हस्तिः एवं हनु च। नाग पांशु पाण्डुभ्यश्चेति वक्तव्यम्। नग शब्दात् पांशु शब्दात् पाण्डु शब्दादपि र प्रत्ययः भवति। नगरम पाण्डुरंगम पाण्डुरम, तो नगः अस्ति अस्य इति नगरम, पांशुः अस्ति अस्य इति पांशुरम, पाण्डुः अस्ति अस्य इति पाण्डुरः। तम सर्वेषाम् अत्र तादृशः विचारः वर्तते। कच्छवा ह्रस्वत्वं च, कच्छु शब्दः अस्य ह्रस्वं भवति, कच्छुरम् इति जायते सामान्येन। अग्रे तावत् अत्र वयं भाष्यग्रन्थं पश्यामः। भाष्यकारः एतस्य व्याख्यानं कथं विदधाति तावत्। भाष्यकारः कथयति अयं मधुशब्दः अस्ति द्रव्यपदार्थकः। मधुशब्दः द्रव्यवाचकः भवति, रसवाची अस्ति रसवाची। आतस्य रसवाची अपि
मधुन्येव हि वर्तते मधु इदं मधुरम इति प्रयुज्यते। तद यह रसवाची तस्य इदं ग्रहणं वर्तते। यदा हि द्रव्य पदार्थस्य ग्रहणं स्यात् यः प्रसज्येत मधु एवं तत्र यदि द्रव्य पदार्थकस्य ग्रहणं स्यात् यः प्रसज्येत मधु अस्मिन् घटे अस्ति। अतः द्रव्य पदार्थकस्य ग्रहणं भवति न वा इति विषये अत्र प्रश्नः भवति। अत्र द्रव्यवाची अत्र मधु शब्दः नास्ति अपितु रसवाची वर्तते। अतएव अत्र मधु शब्दः अस्त्येव द्रव्य पदार्थः अस्ति रसवाची। सामान्येन अत्र मधु शब्दः अस्त्येव द्रव्य पदार्थः द्रव्यवाचकः वर्तते, रसवाची अपि वर्तते। यतो हि रसवाची अपि वर्तते तो मधुनि एव मधु इदं मधुरम इति प्रयुज्यते। यदा रसवाची भवति तस्यापि इत्र ग्रहणं भवितुमर्हति इति एवं रीत्या एतत् सूत्रस्य व्याख्यानम् अत्र कृतं वर्तते। अग्रे तावत् वार्तिककारः कथयति रप् प्रकरणे ख मुख कुञ्जेभ्य उपसंख्या। र प्रकरणस्य अर्थात र प्रत्ययसमत्वर्थे विधान विषये ख इत्यस्य मुख इत्यस्य कुञ्ज इत्यस्यापि ग्रहणं भवति। तेन ख अस्ति अस्य इति खरः, मुखम अस्ति अस्य इति एवं रूपेण तत्र मुखरः इति भवति। एवं कुञ्जः अस्ति अस्य इति कुञ्जरः। तो एदं व्याख्यानम् एतस्य जायते। रप् प्रकरणे क मुख कुञ्जेभ्यः उपसंख्यानं कर्तव्यम्। खरः मुखरः कुञ्जरः। तो एवं एतस्य व्याख्यानम् अत्र कृतम्। अग्रे तावत् वार्तिकं वर्तते नगाच्च, क्षम्यतां नगाच्च। नग शब्दादपि र प्रत्ययस्य विधानं भवति मत वर्तते। नगाः वृक्षाः पर्वताश्च ते सन्ति अस्मिन्। तो एवं एतस्य व्याख्यानं संजातं। फलतः एतानि सर्वाणि सूत्राणि अत्र मतुवः अपवादरूपेण, किन्तु मतुवः अपि तत्र समावेशः भवति इति कृत्वा एते विहित प्रत्ययाः ताभ्यः प्रगतिभ्यः भवन्ति। मतु प्रत्ययो भवति। तेन अत्र नगरम् इति सिद्ध्यति, नगवान् इत्यपि वक्तुमर्हति, किन्तु प्रयोग तत्र नगरः इति शब्दः वर्तते, तस्य प्रयोगः मन्तव्यः इति। तो इत्थम् अद्यतनीयं व्याख्यानं संजातम्। अत्रे विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारत।